इत्युक्ते किं? परीक्षणविषये तु ज्ञातवन्तः, परीक्षणं तु छात्राणां ज्ञानात्मक तेषां ज्ञानविषये ज्ञातुमेव परीक्षा भवति। किन्तु मूल्याङ्कनम् इत्युक्ते किं? वयं विधीनां विषये अपि यदा पठितवन्तः तत्रापि मूल्याङ्कनविषये आसीत्। अर्थात् मूल्याङ्कनम् इत्युक्ते किं? मूल्याङ्कनेन शारीरिक मानसिक वैदिक अंशः ज्ञातुं शक्यन्ते। अर्थात् परीक्षणेन द्वारा केवलं छात्राणां ज्ञानात्मक पक्षस्य मापनं भवितुम् अर्हति, किन्तु मूल्याङ्कनद्वारा छात्राणां मानसिक शारीरिक बौद्धिक इत्यादि सर्वेषु क्षेत्रेषु सः कियत् शारीरिकक्षेत्रे कियत् सुदृढः सः अस्ति, मानसिकक्षेत्रे मानसिकस्तरे सः कियत् सुदृढः अस्ति, बौद्धिकस्तरे सः कियत् सुदृढः अस्ति इत्यादि प्रत्येकस्तरेषु अपि तस्य ज्ञानस्य आकलनं कर्तुं वयं शक्नुमः। पुनश्च किम् अस्ति? मूल्याङ्कनम् आजीवन प्रचल्यमाना एका प्रक्रिया अस्ति। परीक्षा वर्षस्य अन्ते भवति अथवा मासस्य अन्ते भवति, सप्ताहे अपि भवति, किन्तु मूल्याङ्कनम् आजीवनं चलति। यतोहि मूल्याङ्कनं प्रतिदिनं भवति, प्रतिक्षणं छात्राणां मूल्याङ्कनं भवति। अतः मूल्याङ्कनं जन्मतः आरभ्य मृत्युपर्यन्तं प्रत्येकस्मिन् स्तरे तस्य छात्रस्य मूल्याङ्कनं भवति। प्रथमकक्षायाम् आसीत्, सः सङ्गीते कियत् सुदृढः आसीत्, किन्तु यदा मृत्युसमये वृद्धसमये सः कियत् सङ्गीते सुदृढः अस्ति। बाल्यकाले बालानां मूल्याङ्कनं शिक्षकः करोति, किन्तु अन्तिमकाले मूल्याङ्कनं सः छात्रः स्वयं करोति। इदानीं परीक्षा भवति OSSTT मध्ये भवतः संस्कृते कियत् अङ्काः आसीत्, इदानीं भवतः कियत् ज्ञानम् अस्ति। OSSTT परीक्षासमये भवतः कियत् ज्ञानम् आसीत्, इदानीं कियत् भवतः ज्ञानम् अस्ति, उभयोः मध्ये कियत् सम्बन्धः अस्ति, कियत् प्रभेदः अस्ति, एतस्य मूल्याङ्कनं छात्रः इदानीं भवन्तः स्वयमपि कर्तुम् अर्हन्ति। संस्कृत पूर्वं भवन्तः कियत् संस्कृतज्ञानम् आसीत्, भवन्तः पूर्वं कियत् संस्कृते सम्भाषणं कर्तुं समर्थः आसन्, पुनश्च सम्भाषणशिबिरात् गमनात् परं भवतः कियत् ज्ञानवर्धनम् अभवत्, एतयोः मध्ये भवन्तः स्वयं मूल्याङ्कनं कर्तुम् अर्हन्ति। अतः मूल्याङ्कनं किम् अस्ति? आजीवनं चलति, आदितः अन्तपर्यन्तम्, अर्थात् जन्मतः आरभ्य मृत्युपर्यन्तं मूल्याङ्कनं सर्वदा चलति। शिक्षाक्षेत्रे अस्य मूल्याङ्कनं कथं भवति? अध्यापकानां शिक्षणे कियत् सफलं जातम्, अर्थात् ये अध्यापकाः आसन् ते वर्षं पाठितवन्तः छात्रान्, किन्तु वर्षस्य अन्ते ते कियत् सफलतां प्राप्तवन्तः, तेषां कक्षायाः छात्राः कियत् अधिकं पठन्ति। गतवर्षे कस्यचित् छात्रस्य संस्कृते 100तः 55 अङ्कान् आनीतवान् आसीत्, किन्तु ऐसमः तस्य छात्रस्य विकासः अभवत् अथवा न अभवत् सः दृष्ट्वा लिखितवान्। परीक्षाद्वारा वयं ज्ञातुं न पारयामः। यदि छात्रः अन्यस्य सहायतां नीत्वा लिखति तर्हि परीक्षाद्वारा वयं मापनं कर्तुं न पारयामः, किन्तु मूल्याङ्कनद्वारा तस्य प्रकृतपक्षे ज्ञानस्य वृद्धिः अभवत् अथवा न अभवत् एतस्मिन् विषये अपि ज्ञातुं पारयामः। अतः शिक्षकाणां किं भवति, शिक्षणे अपि तेषां कियत् लाभवान् ते अभवन् इत्यादि विषये अपि मूल्याङ्कनद्वारा ज्ञातुं पारयामः। पुनश्च छात्राणां विषयग्रहणं कियत् अभवत् अथवा सफलं जातम् अथवा न जातं, तस्मिन् विषये अपि वयं ज्ञातुं पारयामः। केवलं वयं पाठयित्वा आगच्छामः, किन्तु छात्राः अस्माकं विषयम् अवगच्छन्ति अथवा न अवगच्छन्ति, तदपि अस्माकं कश्चन मूल्याङ्कनस्य अंशः भवति। शिक्षणविधीनां समीकरणे शिक्षास्तरस्य उन्नतीकरणे च मूल्याङ्कनं सहायकं भवति। अन्ते अस्ति एव पूर्वमेव उक्तवान्, अस्माकं शिक्षणस्य स्तरः कियत् अस्ति, वयं ये मन्दबुद्धिनः बालकाः सन्ति तेषां कृते कथं पाठयामः, इदानीं ये छात्राः सन्ति अर्थात् ये ज्ञानी छात्राः सन्ति तेषां कृते कथं पाठयामः, उभयोः मध्ये तारतम्यं भवति अथवा न भवति इत्यादि सर्वेषु विषयेषु वयं किं कुर्मः, शिक्षणविधिः अर्थात् विधिः अर्थात् ये प्रत्यक्षविधिः परोक्षविधिः अनुवादविधिः भवतु अथवा आरोह अवरोह पद्धतिः भवतु, एते प्रत्येकेषु विधिविषये अपि अस्माकं किं भवति, मूल्याङ्कनं भवति। मूल्याङ्कनात् परमेव वयं पुनः किं कुर्मः, तस्मिन् क्षेत्रे पुनः किञ्चित् परिवर्तनम् अपि कर्तुं शक्नुमः। अतः प्रत्येकं कार्यं पश्यन्तु, यत्र कुत्रापि अस्ति अन्ते एव किं भवति, मूल्याङ्कनं भवति एव। मूल्याङ्कन इति शब्दस्य सरलम् अर्थं यदि भवन्तः ज्ञातुम् इच्छन्ति चेत् समीक्षा इति अपि भवन्तः स्वीकर्तुम् अर्हन्ति। समीक्षा अपि तस्य कर्तुं शक्नुमः वयं। मूल्याङ्कनं समीक्षा प्रायतः समान अर्थः भवति। शिक्षणविधिसन्दर्भे अपि कियत् सफलतां वयं प्राप्तवन्तः, प्रत्यक्षपद्धतिद्वारा यदि वयं पाठयामः वयं किं सफलतां प्राप्नुमः अथवा न इत्यादि विषये अपि वयं ज्ञातुं पारयामः। अग्रे अस्ति मूल्याङ्कनस्य प्रकाराः। मूल्याङ्कनं अहं पूर्वम् उक्तवान् एव, मूल्याङ्कनं द्विविधं भवति। एकम् अस्ति आन्तरिकमूल्याङ्कनम्, अन्यम् एकमस्ति बाह्यमूल्याङ्कनं।
कश्चन अत्यन्त महत्त्वपूर्ण नाम बिन्दुः एतद् वर्तते। यतोहि बहुवारमपि परीक्षासु पृच्छति तद् CBT भवतु अथवा OSSTET भवतु अथवा CTET भवतु, प्रत्येकपरीक्षानिमित्तम् एतादृशप्रश्नाः तु आगच्छन्ति एव। मूल्याङ्कनं कतिविधम् इति अथवा मूल्याङ्कनस्य प्रकारः कियत् इति। अतः तत्र लेखितुं पारयामः मूल्याङ्कनं द्विविधम् इति। अतः प्रारम्भिकसमये अस्ति आन्तरिकमूल्याङ्कनं, द्वितीये अस्ति बाह्यमूल्याङ्कनं। जानीमः इदानीम् आन्तरिकमूल्याङ्कनं किं, पुनश्च बाह्यमूल्याङ्कनं किं। प्रथमेव अस्ति आन्तरिकमूल्याङ्कनं। शैक्षणिकसत्रे अर्थात् शैक्षिकसत्रे, अत्र शैक्षिकस्थाने शैक्षिण अभवत्। शैक्षिकसत्रे कृतानां सर्वेषां कार्यक्रमाणां दैनिकगतिविधीनां च परीक्षणम् आन्तरिकमूल्याङ्कनं भवति। आन्तरिकमूल्याङ्कनम् अर्थात् प्रतिदिनं यद् भवति अस्माकं दैनन्दिनगतिविधिमध्ये यद् वयं पश्यामः, दैनन्दिनस्तरे यद् वयं किमपि कुर्मः, अर्थात् कक्षामध्ये यत् किमपि पाठयामः, तस्य प्रत्येकस्य अंशविषये अपि वयं चिन्तनं कुर्मः। तस्य परीक्षणमेव भवति मूल्याङ्कनम्। अर्थात् प्रतिदिनं शिक्षाक्षेत्रे वयं यत् किमपि कुर्मः तस्य परीक्षणम् एव मूल्याङ्कनं भवति। अग्रे अस्ति एतादृशं मूल्याङ्कनम् अत्युत्तमं भवति। एतादृशं यत् मूल्याङ्कनम् अर्थात् आन्तरिकमूल्याङ्कनं प्रतिदिनं यत् किमपि वयं कृतवन्तः अन्ते तस्य मूल्याङ्कनं कुर्मः। अद्य अहं सिंहशशकथाविषयं पाठितवान्, कति छात्राः एतद् विषयम् अवगतवन्तः, कति छात्राः प्रश्नानाम् उत्तरं दातुं शक्नुवन्ति, कति छात्राः गृहकार्यं कृत्वा आनीतवन्तः, कति छात्राः पञ्चतन्त्रविषये इतोपि श्रोतुम् इच्छन्ति। एतत् सर्वं तस्य मूल्याङ्कनं भवति। उदाहरणम् एव अहं स्थापितवान् कथायाः। अतः एतत् किं भवति, दैनन्दिनमूल्याङ्कनं भवति। यत् प्रतिदिनं शिक्षकः यत् किमपि करोति अन्ते तस्य मूल्याङ्कनं करोति। अद्य शिक्षकः पञ्चसुभाषितानि पाठितवान्। पुनश्च सः पश्यति कक्षा अन्ते कति छात्राः सुभाषितानि वक्तुं सन्ति, कति छात्राः तस्य भावार्थं स्मरणे अस्ति भावार्थं छात्राणाम्। एतत् सर्वम् एव भवति आन्तरिकमूल्याङ्कनस्य एव अंशः। प्रश्नः भवितुम् अर्हति एव परीक्षायां, सिंहशशकथां शिक्षकः पाठयति, अन्ते छात्राः उत्तराणि वदन्ति, एतत् किं भवति? एतत् शिक्षकः आन्तरिकमूल्याङ्कनं भवति। एवमपि प्रश्नः भवति। अग्रिमः बिन्दुः अस्ति आन्तरिकमूल्याङ्कनं छात्राणां दैनन्दिनप्रगति, उक्तवान् एव गृहकार्य, विभिन्नसाहित्यिककार्यक्रमेषु प्रदर्शितं कौशलं, यत् वयं सेमिनार् इति वक्तुं शक्नुमः, परन्तु सेमिनार् तु उच्चस्तरे भवति, किन्तु विद्यालयस्तरे किं भवति, भाषण इत्यादि स्पर्धा भवति। सामयिकपरिणामं च आश्रित्य भवति। अर्थात् आन्तरिकमूल्याङ्कनं दैनन्दिनक्षेत्रे गृहकार्यं छात्रः करोति अथवा न करोति, श्रेणीकार्ये छात्रः कियत् सक्रियः भवति, पुनश्च भाषणस्पर्धा भवतु, हस्तलेखनं भवतु, इत्यादिषु स्तरेषु सः कियत् सक्रियः अस्ति इत्यादि सर्वेषां विषये एव अत्र मूल्याङ्कनं भवति। एतदेव भवति आन्तरिकमूल्याङ्कनम् इति। अतः आन्तरिकमूल्याङ्कनम् अत्यन्तं आवश्यकं भवति शिक्षाक्षेत्रे। अग्रे अस्ति बाह्यमूल्याङ्कनं। बाह्यमूल्याङ्कनं विद्यालये, शैक्षिकसंस्थाभिः, विश्वविद्यालये च आयोजितपरीक्षाद्वारा भवति। एतत्तु आसीत् आन्तरिकमूल्याङ्कनं। किन्तु बाह्यमूल्याङ्कनं कुत्र भवति? आन्तरिकमूल्याङ्कनं विद्यालयस्तरे, महाविद्यालयस्तरे पर्यन्तं भवितुम् अर्हति, किन्तु बाह्यमूल्याङ्कनं कुत्र भवति? न बाह्यमूल्याङ्कनं शैक्षिकसंस्थाभिः पुनश्च विश्वविद्यालये च आयोजितं भवति। एताः संस्थाः किं कुर्वन्ति? बाह्यमूल्याङ्कननिमित्तं व्यवस्थां कुर्वन्ति। तत्र किं भवति? एतासु परीक्षासु छात्रेभ्यः लिखितानाम् उत्तराणां कृतस्य कार्यस्य आधारेण अङ्कानां वितरणं कथ्यते। अर्थात् अत्र छात्रः यत् किमपि लिख्यति, लेखनं करोति, तद् आधारेण एव किं भवति? प्रमाणपत्रं भवतु, यत् किमपि प्रदानं भवति। सामान्यरूपेण वक्तुं शक्नुमः, अस्माकं संस्कृतक्षेत्रे यद् भवति, वाग्वर्धिनी भवतु, सङ्गोष्ठी भवतु, एतत् सर्वं तु विद्यालयस्तरे न भवति। विद्यालयस्तरे भाषणस्पर्धा भवति, किन्तु तदेव किञ्चित् बृहत् रूपेण भवति विश्वविद्यालयस्तरे, शैक्षिकसंस्थासु भवति। तत्र किं भवति? वाग्वर्धिनी, सङ्गोष्ठी इत्यादि नाम्ना तत्र परिचिता भवति। अतः अत्र किं भवति? बाह्यमूल्याङ्कनं भवति। तत्र छात्रः कियत् अधीतवान्, तस्य ज्ञानं कियत् अस्ति इत्यादि सर्वं विषयं तत्र ते निर्धारणं कुर्वन्ति। अतः एतत् कुत्र भवति? बाह्यमूल्याङ्कनं विद्यालयस्तर अपेक्षया अत्र कुत्र भवति? विश्वविद्यालयस्तरे भवति। विभिन्न उपकरणानि सन्ति एव तत्र। फिजिकल् मूल्याङ्कनं ते कर्तुम् अर्हन्ति। सः
प्रथमवारं यदा किं धावनं करोति कियत् समयाभ्यन्तरे गच्छति, द्वितीयवारं यदा करोति कियत् समयाभ्यन्तरे गच्छति, अन्ते मूल्याङ्कनं करोति, एषः जातीयप्रतियोगितां प्रति गन्तुं समर्थः अस्ति वा नास्ति, एतत् सर्वं बाह्यमूल्याङ्कनस्य एव अङ्गः भवति एव। अतः मूल्याङ्कनस्य कश्चन इतोपि मुख्य अंशः अस्ति, तद् भवति बाह्यमूल्याङ्कनम्। आशा करोमि भवन्तः मूल्याङ्कन अर्थात् आन्तरिकमूल्याङ्कनं पुनश्च बाह्यमूल्याङ्कनमध्ये प्रभेदं ज्ञातवन्तः इति। अग्रे गच्छामः। मूल्याङ्कनस्य उद्देश्यानि कानि कानि सन्ति, किमर्थं मूल्याङ्कनस्य आवश्यकता शिक्षाक्षेत्रे अभवत्, इदानीं तद् जानीमः। अनन्तरं साधनानि विषये अपि चर्चां कुर्मः। मूल्याङ्कनस्य उद्देश्यं किम् आसीत्, छात्राणां बुद्धिसङ्ख्यानुगुणं विभाजनं। प्रत्येकस्य बिन्दुविषये एव किञ्चित् स्पष्टतां करोमि। प्रथमबिन्दुः अस्ति बुद्धि अनुगुणं विभाजनं। चिन्तयन्तु, कक्षायाम् अस्माकं यत् अस्ति RT 2009 नियमानुसारं तत्र एकस्यां कक्षायां कियत् छात्राः भवेन्, नाम अधिकाधिक 40 छात्राः भवेन्। अतः छात्राणां तत्रापि किं भवति, मूल्याङ्कनं भवति। ये छात्राः सम्यक् रूपेण पठितुम् अर्हन्ति अथवा येषां नाम सङ्गीतक्षेत्रे किञ्चित् दक्षता अस्ति अथवा अन्य भिन्नभिन्नस्तरेषु दक्षता अस्ति, तेषाम् एकं भिन्नगणः भवति। इतोपि एकम् उदाहरणं प्रदानम् अत्र करोमि। वयं प्रायतः यदि उत्कलीयविश्वविद्यालयान् पश्यामः, तत्र किं भवति, संस्कृत-हिन्दी-छात्रान् दृष्ट्वा तत्र मूल्याङ्कनं कुर्वन्ति। ये संस्कृतछात्राः सन्ति तेषां विभाजनं भवति, ये हिन्दीछात्राः सन्ति तेषाम् अन्यगणः भवति। अर्थात् किं भवति, अत्र छात्र अनुगुणं बुद्धि किं तेषां ज्ञानानुगुणम् एतस्य विभाजनम् अपि भवति। अग्रे अस्ति छात्राणाम् अभिरुचि अनुगुणं वृत्तिग्रहणे पथप्रदर्शनं। प्रायतः वयं पश्यामः, ये केपि अस्माकम् उत्कलीयस्तरे सन्ति ते सर्वे किं कुर्वन्ति, दशमी समाप्तम् अग्रे ITI प्रवेशं कुर्वन्ति, केचन +2 मध्ये प्रवेशं कुर्वन्ति, विकल्पः नास्ति एव। किन्तु मूल्याङ्कनद्वारा किं भवितुम् अर्हति, मूल्याङ्कनमध्ये वयं पश्यामः छात्रस्य रुचिः कुत्र अस्ति। सः सैन्स् पठितुम् इच्छति अथवा कामर्स् पठितुम् इच्छति अथवा IT मध्ये गन्तुम् इच्छति अथवा आर्ट्स् पठितुम् इच्छति, तस्य रुचिः कुत्र अस्ति। तस्य रुचिः यदि तकनीकी क्षेत्रे अस्ति, टेक्नालजि क्षेत्रे अस्ति, तर्हि तस्य प्रवेशः ITI मध्ये भवतु। किन्तु तस्य इच्छा यदि भवति इतिहासपठने, भूगोलपठने, भारतस्य इतिहासं ज्ञातुम् इच्छा अस्ति, आर्ट्स् पठतु सः। किन्तु इदानीं तथा मूल्याङ्कनं न भवति, छात्राणाम् एतादृशं मूल्याङ्कनं न भवति। यस्मात् कारणात् किं भवति, छात्राः स्वेच्छया विषयान् स्वीकुर्वन्ति, अन्ते समस्यायाः सम्मुखीनं भवन्ति। पठने तु इतिहासे इच्छा भवति, किन्तु परिवारजनाः ये सन्ति ते वदन्ति भवान् एतत् पठतु, अन्यथा सैन्स् पठतु, अन्यथा कामर्स् पठतु। येन किं भवति, छात्राः तस्मिन् क्षेत्रे गच्छन्ति, स्वस्य रुचिं ते दर्शयितुं समर्थाः न भवन्ति। अतः तेषां वृत्तिग्रहणे अपि समस्या भवति। अतः छात्राणाम् अभिरुचि अनुगुणं वृत्तिग्रहणे अपि मूल्याङ्कनं किं करोति, मार्गदर्शनं कारयति। छात्राणां दैनन्दिनजीवने समागतानां समस्यानां परिष्कार उपायाः सूचनं। दैनन्दिनजीवने ये समस्याः आगच्छन्ति तासां समस्यानां समाधानं ते कथं करिष्यन्ति, तदर्थम् अपि उपायः ददाति। कः ददाति, मूल्याङ्कनम् एव ददाति। अग्रे अस्ति छात्राणां सामर्थ्यानां बलहीनतानां च अनुसरणं। छात्राः ये सन्ति तेषां सामर्थ्यानुसारं पुनश्च तेषां सामर्थ्यानुगुणं किं, कः छात्रः सुभाषितानि रटितुम् अर्हति, कः छात्रः सुभाषितानि मुखस्थं कर्तुं न समर्थः भवति। अतः तेषां ज्ञानानुगुणं तेषां कृते अपि दायित्वप्रदानं। कक्षां वयं गच्छामः, 5 छात्राः सुभाषितं सम्पूर्णरूपेण मुखस्थं कृत्वा आगन्तुं समर्थाः सन्ति, किन्तु अन्ये केचन छात्राः सन्ति ये सुन्दररूपेण चित्राणि कुर्वन्ति। अतः यदा वयं किं गृहकार्यं दद्मः, ये सुन्दरचित्राणि कर्तुं समर्थाः भवन्ति तेषां कृते वदामः भवन्तः सुन्दरहस्ताक्षरेण सुभाषितानि लिखित्वा आनयन्तु। ये रटित्वा आगन्तुं शक्नुवन्ति ते रटनं कृत्वा आगच्छन्तु। अतः मूल्याङ्कनेन द्वारा छात्राणां ज्ञानवर्धनाय अपि सम्यक् भवति। मूल्याङ्कन आधारेण विविधानां पाठशालाभिः सम्पादितानां प्रगत्युत्तोलनम्। अर्थात् वयं बहुवारं पश्यामः न्यूस् मध्ये यद् कदाचित् सूचना आगच्छति, इदानीं ये सन्ति छात्राः प्रैवेट् विद्यालयानां संख्यावर्धनं भवति, सर्वकारीयविद्यालयः पिधानं भवति। तस्य कारणं किं भवति, मूल्याङ्कनं भवति। कस्मिन् क्षेत्रे छात्राः अधिकं गच्छन्ति, नाम प्रैवेट् क्षेत्रे अधिकाः छात्राः गच्छन्ति, सर्वकारीयक्षेत्रे छात्राः न आगच्छन्ति। अतः उभयोः मध्ये सर्वकारः किं करोति, मूल्याङ्कनं करोति, किमर्थं न गच्छन्ति इति। इदानीं पश्यन्तु, स्मार्ट् विद्यालयः भवति, सर्वकारीयविद्यालयः अपि स्मार्ट् भवन्ति। तस्य कारणं किं, प्रैवेट् विद्यालयान् दृष्ट्वा एव स्मार्ट् विद्यालयः भारते उत्कले भवति। तथैव आङ्ग्लविद्यालयान् दृष्ट्वा एव सर्वकारः
ओडिशा मध्ये ओडिशा आदर्शविद्यालय निर्माणं करोति। एते सर्वे कथं भवति न मूल्याङ्कनं द्वारा। अस्माकं शिक्षाक्षेत्रे कुत्र कुत्र दोषाः आसन् तान् दोषान् निवारणाय एव किं भवति मूल्याङ्कनम् अत्यन्त आवश्यकं भवति। अन्यथा मूल्याङ्कनेन विना समस्याः समाधानं भवितुमेव न अर्हति। मूल्याङ्कनस्य साधनानि के के सन्ति? निबन्धरूपपरीक्षाः, लिखितनिबन्धरूपपरीक्षा भवितुम् अर्हति। सामान्यक्षेत्रे अहं वदामि, पूर्वमेव उक्तवान्, मूल्याङ्कनस्य अंशः अस्ति परीक्षा। परीक्षायाः अंशः नास्ति मूल्याङ्कनं, मूल्याङ्कनस्य अंशः वर्तते परीक्षा। अतः निबन्धपरीक्षा, लिखितनिबन्धपरीक्षा, यत्र एसे भवतु, लाङ्ग् टैप् क्वश्चिन् भवतु। विद्यालयस्तरे तु वयं लिखामः एसे, किन्तु विश्वविद्यालयस्तरे सा एव एका प्रतियोगिता भवति। पुनश्च वस्तुनिष्ठप्रश्नः, अर्थात् यत् काम्पिटिटिव् एक्साम् भवति तादृशः अपि भवितुम् अर्हति। मौखिकपरीक्षा, साक्षात्कारः, पुनश्च जीवन इतिहासविधय एतदपि अस्ति, अर्थात् केस् स्टडि अपि अस्ति। एते सर्वे मूल्याङ्कनस्य साधनानि केचन वर्तन्ते। पुनश्च मापकपट्टिका अर्थात् रेटिङ्ग् स्केल् भवति। रेटिङ्ग् स्केल् इत्युक्ते किञ्चित् स्पष्टतां करोमि। यथा कश्चित् क्रीडाविद् भवतु अथवा भारतस्य अर्थनीतिः पश्यन्तु, 2009 मध्ये कियत् आसीत्, 2010 मध्ये वर्धनम् अभवत् वा न, 2011 मध्ये अस्माकं यद् किम् अस्ति अर्थनीतिः ग्रो करोति वा न करोति इत्यादि प्रत्येकस्मिन् विषये तत् किं भवति, एकं मापदण्डं भवति, रेटिङ्ग् स्केल् भवति। क्षम्यतां, रेटिङ्ग् एतत्तु अन्यस्मिन् विषये उक्तवान्। रेटिङ्ग् स्केल् अर्थात् यदा वयं किमपि आर्डर् कुर्मः, यथा फ्लिप्कार्ट् भवतु, अमेज़ान् भवतु, अनन्तरं ते किं वदन्ति, भवान् 5 स्टार् ददातु अथवा 4 स्टार् ददातु, एतदेव अस्ति मापनम् इति। अहं तद् रेटिङ्ग् भिन्नं मापनं विषये अहं गतवान्। तदेव रेटिङ्ग् स्केल् वर्तते। अर्थात् भवान् इदानीं कस्टमर् केर् प्रति अपि दूरवाणीं करोति चेत् सः वदति, भवान् कृपया 5 स्टार् ददातु इति, अनन्तरं फीड्बेक् सम्यक् रूपेण ददातु इति। यत्किमपि प्रोडक्ट् वयं पश्यामः, अप्लिकेशन् अपि पश्यामः, तत्रापि रेटिङ्ग् भवति, 4.3 भवति अथवा 4.2 भवति। यत् सम्यक् भवति तदेव रेटिङ्ग् भवति। अतः रेटिङ्ग् द्वारा अपि वयं मूल्याङ्कनं कर्तुं छात्राणां शक्नुमः। अग्रे अस्ति निदानात्मकपरीक्षा भवतु, बुद्धिपरीक्षा भवतु, अभिरुचि अनुगुणं परीक्षा भवतु, आसक्तिपरीक्षा, प्रयोजनप्रविधेः, एते सर्वे एव केषाम् अंशाः सन्ति, मूल्याङ्कनस्य अंशाः एव वर्तन्ते। एतैः एव वयं मूल्याङ्कनस्य मापनं कर्तुं शक्नुमः, ज्ञातुं शक्नुमः। कश्चन अत्यन्तं महत्त्वपूर्ण अंशः अस्ति, परीक्षण पुनश्च मूल्याङ्कनयोः मध्ये कः भेदः। बहु कश्चन मुख्यबिन्दुः एव भवति एव। मूल्याङ्कनेन शारीरिकमानसिकबौद्धिक अंशान् ज्ञातुं शक्यन्ते। मूल्याङ्कनद्वारा किं भवति, छात्राणां शारीरिकस्तरे सः कियत् सुदृढः अस्ति, कदाचित् शारीरिकस्तरे कियत् फिट् अस्ति, तद् ज्ञातुं वयं कदापि परीक्षां कर्तुं न शक्नुमः। सः कियत् फिट् अस्ति शारीरिकस्तरे तद् ज्ञातुं परीक्षा तु न भविष्यति। मानसिकस्तरे सः कियत् सुदृढः अस्ति, बौद्धिकस्तरे सः कियत् सुदृढः अस्ति इत्यादि सर्वं ज्ञातुं किं भवति, छात्राणां मूल्याङ्कनं भवति। मूल्याङ्कनम् अर्थात् यथा प्रोडक्ट् मोबैल् यदा वयं क्रयं कुर्मः तदा किं भवति, बेट्री केपासिटि कियत् अस्ति, बेट्री केपासिटि 4.2 अस्ति इति पश्यामः। पुनश्च पश्यामः हेङ्ग् भवति अथवा न भवति इत्यादि, डिस्प्ले एतस्य कथमस्ति इत्यादि सर्वेस्मिन् विषये किं भवति, रेटिङ्ग् भवति। अतः तदनुगुणं सः शारीरिकस्तरे कियत् सुदृढः अस्ति वा नास्ति, मानसिकस्तरे सः सुदृढः अस्ति अथवा नास्ति, एतत् सर्वं किं भवति, रेटिङ्ग् वत् एव भवति। अतः मूल्याङ्कनद्वारा छात्रस्य एतेषु सर्वेषु विषयेषु वयं ज्ञातुं पारयामः। परीक्षणेन अंशतया छात्रस्य व्यक्तित्वं मापयितुं शक्यते। परीक्षणं कुर्मः, परीक्षणमध्ये किं भवति, छात्रस्य सामान्यरूपेण ये प्रश्नाः वयं पृच्छामः तान् प्रश्नान् एव सः उत्तरं ददाति। अतः अनेन छात्राणां सामान्यपरीक्षणं भवति। पूर्णरूपेण तस्य व्यक्तित्वं मापयितुं वयं न शक्नुमः। परीक्षा अस्ति, अतः किं भवति, सः उत्तमरूपेण व्यवहारं करिष्यति कदाचित्। यथापि B.एड् मध्ये भवति, परीक्षा अस्ति, अतः छात्राः उत्तमं व्यवहारं कुर्वन्ति, किन्तु परीक्षायाः अन्ते ते सम्यक् व्यवहारं न कुर्वन्ति। अतः आवर्षं छात्राणां किं भवति, मूल्याङ्कनं भवति। मूल्याङ्कनेस्ते पश्यन्ति, छात्रः संस्कृतभाषया व्यवहारं करोति अथवा न करोति, छात्रः संस्कृतेन स्वस्य अन्यत्र व्यवहारं करोति अथवा न करोति, अन्यैः साकं तस्य व्यवहारः कीदृशः अस्ति, शिक्षकैः साकं तस्य व्यवहारः कीदृशः अस्ति, तस्य कार्यदक्षता कियत् अस्ति इत्यादि सर्वेषु विषयेषु सः किं करोति, मापनम् एव करोति। अतः मूल्याङ्कनं किं भवति, आवर्षं चलति। मूल्याङ्कने छात्र पूर्णतया व्यक्तित्वं मापयितुं शक्यते। परीक्षणेन मूल्याङ्कनं लिखितमौखिक उभयपरीक्षाद्वारा अनयोः मध्ये मापयितुमेव शक्नुमः वयम्। अर्थात् परीक्षणम् अर्थात्
परीक्षणं द्विविधमपि पूर्वम् उक्तवान्। लिखितमौखिकपरीक्षाद्वारा एव वयं छात्राणां ज्ञानस्य आकलनं कर्तुं शक्नुमः, किन्तु मूल्याङ्कनं द्वारा तस्य सम्पूर्णजीवनवृत्तान्तम् अपि वयं ज्ञातुं पारयामः। सः कियत् सुदृढः अस्ति, कियत् सः सम्यक् कार्यं करोति इत्यादि सर्वेषु विषयेषु वयं ज्ञातुं पारयामः। अतः मूल्याङ्कनमपि तथैव अत्यावश्यकम् अस्ति यावत् शिक्षणस्य आवश्यकता अस्ति। एतावदेव आसीत् एव मूल्याङ्कन पुनश्च परीक्षणमध्ये प्रभेदविषये। प्रश्नः अस्ति मूल्याङ्कनं कतिविधम्? अयं प्रश्नः 2016 मध्ये एव आसीत्। 16 मध्ये प्रश्नः आसीत् मूल्याङ्कनं कतिविधम् इति। वक्तुं शक्नुमः मूल्याङ्कनं द्विविधम्, आन्तरिकमूल्याङ्कनं बाह्यमूल्याङ्कनम् इति। आन्तरिकमूल्याङ्कनं विद्यालयस्तरे चलति, बाह्यमूल्याङ्कनं विश्वविद्यालयशैक्षिकसंस्थासु एव भवति। अग्रिमप्रश्नः, संस्कृतभाषायां मूल्याङ्कनस्य महत्त्वम् अस्ति। किमर्थम् अस्ति? छात्राणां प्रगतेः ज्ञानविषये ज्ञातुम्, उद्देश्यानां प्राप्तिनिमित्तं सहायक, व्यक्तिगतमार्गदर्शने सहायकः तदर्थम्, अथवा उपरोक्त सर्वे। अत्र समुचितविकल्पः भवति मूल्याङ्कनेन वयं छात्राणां प्रगतिविषये ज्ञानं प्राप्तुं शक्नुमः। द्वितीये उद्देश्यानां प्राप्तिनिमित्तमपि सहायकः भवति मूल्याङ्कनं, पुनश्च व्यक्तिगतमार्गदर्शने अपि सहायकं भवति। अतः उपरोक्त सर्वे एव अत्र सम्यक् उत्तरं भवति। तर्हि एतदेव आसीत् मूल्याङ्कनसन्दर्भे ये विषयाः, तान् अत्र अहं चर्चामपि कृतवान्। पुनश्च वयं मित्राणि पुनः 8 सम्भवति चेत् मिलामः। तत्र वयं पेपर् 1 सम्बन्धीय कमपि विषयं चर्चां कुर्मः। अन्यथा अन्ये ये केपि विषयाः सन्ति संस्कृतशिक्षणसम्बन्धी अथवा कवीनां सन्दर्भे अपि तत्र चर्चां कुर्मः। एतावत् अहं विरमामि, पुनः मिलामः। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।